ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೊದಲಿಗೆ ಗಣೇಶ ಸ್ತುತಿಯ ಪ್ರಾರಂಭಸನ ವಕ್ರತುಂಡ ಮಹಾಕಾಯ ಕೋಟಿ ಸೂರ್ಯ ಸಮಪ್ರಭಾ ನಿರ್ವಿಘ್ನಂ ಕುರು ಮೇ ದೇವ ಸರ್ವ ಕಾರ್ಯೇಷ ಸರ್ವದಾ ಗುರು ಸ್ತುತಿ ಗುರು ಬ್ರಹ್ಮ ಗುರು ವಿಷ್ಣುಃ ಗುರುರ್ ದೇವೋ ಮಹೇಶ್ವರಃ ಗುರು ಸಾಕ್ಷಾತ್ ಪರಬ್ರಹ್ಮಃ तस्मै श्रीगुरुवे नमः श्रीमद्भगवद्गीता अथ ध्यानम् ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ना घ्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवती अष्टादशाध्यायिनीं अम्ब त्वामनुसन्धधामि भगवद्गीते भगवद्वेषिणी नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दाय तपत्रनेत्र येन त्वया भारततैलपुनः प्रज्वालितो यप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहि नमः सर्वोपानिषदो गावो दोग्धगोपालनन्दनः पार्थो वत्स दुग्धं गीतामृतं महत् वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु भीष्मद्रोणतट जयद्रतजल गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन अश्वत्थामविकर्णघोरमकर दुर्योधनवर्तिनी स्तोर्णा खलु पाण्डवैरणनदी कैवर्तक केशवः पाराशर्यवच सरोजमबलं गीतार्थगन्धोत्कटं नानाख्यानकेसरं हरिकथा बोधितम् लोके सज्जनषट्पधै रहरहः पेपीयमानम् मुदा भूयद्भारतपङ्कजम् कलिमलप्रध्वंसि नः श्रेयसे मोकम् करोति वाचालम् अङ्गुम् लङ्घयते गिरिं वन्दे परमानन्दमाधवं यं ब्रह्मावरुणेन्द्ररुद्रमरुतः स्तु दिव्यस्तवैः वेद्यैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गते मनसा पश्यन्ति यं योगिनो यस्यान्तं न विधु सुरासुरगणाः देवाय तस्मै नमः